इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि झाः। आदौ मुख्याः वार्ताः। विदेशमन्त्री एस जयशंकरः अवदत् यत् भारतस्य प्रमुखः कूटनीतिकोद्देश्यः आगामी दशाब्देषु अनुकूलोर्जा सम्पन्नस्य वातावरणस्य निर्माणम् इत्यस्ति। छत्तीसगढ़स्य बीजापुर जनपदे अद्य 22 नक्सलवादिनः आत्मसमर्पणम् अकुर्वन्। राष्ट्रिय स्वयंसेवक संघः RSS इति विजयदशम्यां स्वशतवर्षपूर्त्यवसरे सामाजिक सहभागितां प्रोत्साहयितुम् अनेकान् कार्यक्रमान् आयोक्ष्यते। राष्ट्रमद्य भारतीय स्वातन्त्र्य संग्राम दिवसमालक्ष्य भारतस्य स्वातन्त्र्य संग्रामस्य महाक्रान्तिकारिभ्यः भगत सिंहाय, शिवराम राजगुरवे, सुखदेव थापराय इत्येतेभ्यश्च श्रद्धाञ्जलिं निवेदयति। सममेव प्रधानमन्त्री श्री नरेन्द्र मोदी अवोचत् यत् स्वातन्त्र्यस्य न्यायस्य च कृते तेषां निर्भीक प्रयासः देशस्य जनान् सर्वदापि प्रेरयिष्यति। अपि च क्रीडावार्तासु नवदिल्ल्यां खेलो इंडिया पैरा प्रतिस्पर्धासु लक्ष्यवेध प्रतिस्पर्धायां पैरालम्पिक पदक विजेत्री शीतल देवी इत्येषा स्वर्णपदकं, पायल नागः इत्येषा रजतपदकं, ज्योतिः च कांस्यपदकं विजितवती। अथ वार्ताः विस्तरेण। विदेशमन्त्री एस जयशंकरः अवदत् यत् भारतस्य प्रमुख कूटनीतिकोद्देश्यः आगामी दशाब्देषु अनुकूलोर्जा सम्पन्नस्य वातावरणस्य निर्माणम् इत्यस्ति। ह्यः मुम्बई नगरे कस्मिंश्चित् सञ्चारमाध्यमिकानां कार्यक्रमे भाषमाणः डॉ जयशंकरः अवदत् यत् दशाब्देषु वैश्वीकरणस्य गुणान् श्रुत्वा अद्य विश्वम् औद्योगिक नीतिभिः निर्यात नियन्त्रणैः शुल्कयुद्धैश्च संघर्ष्यमाणमस्ति। सः अवोचत् यत् विश्वस्य पञ्चमार्थव्यवस्थात्वेन भारतेन ऊर्जा सम्बन्धानां कश्चन व्यापकः संग्रहः स्थापनीयः। To ensure that we have a favorable energy environment for coming decades is understandably one of our key diplomatic objectives. Beyond fossil fuels, it extends to developing and deploying renewables on a large scale, as well as exploring the potential of small modular reactors. The world of AI and the world of EV are going to generate much higher energy demands on top of the natural needs of greater prosperity. If data is the new oil, then data centers are the new refineries and they will need to be powered. विदेशमन्त्री अवदत् यत् सबका साथ सबका विकास इति विचारः देशस्य विदेशनीतावपि प्रवर्तते। तेन उक्तं यत् भारतं तेषु कतिपयेषु देशेषु परिगण्यते येन रूस, यूक्रेन, इस्राएल, ईरान लोकतन्त्रात्मक पश्चिम वैश्विक दक्षिण ब्रिक्स क्वाड देशैः सह मिलित्वा सहभागिताविष्कर्तुं शक्यते। सः प्रोक्तवान् यत् सुरक्षा सदृशेषु संवेदनशील क्षेत्रेषु भारतीय कूटनीतिः सुनिश्चयति यत् अस्माकं सशस्त्र बलानां व्यवसायिनां च पार्श्वे व्यापक विकल्पाः भवेयुः। छत्तीसगढ़स्य बीजापुर जनपदे अद्य 22 नक्सलवादिनः आत्मसमर्पणम् अकुर्वन्। एतेषु 2 महिलेऽपि आस्ताम्। एतेषां नक्सलवादिनामुपरि आहत्य 11 लाख रूप्यकाणां पुरस्कारराशिः अपि समुद्घोषितः आसीत्। राज्य सर्वकारस्य नीत्यन्तर्गतम् आत्मसमर्पण कृतवद्भ्यः नक्सलवादिभ्यः 25,000 रूप्यकाणां प्रोत्साहन राशिः अपि प्रदत्तः। राष्ट्रिय स्वयंसेवक संघः RSS इति विजयदशम्यां स्वशतवर्ष पूर्त्यवसरे सामाजिक सहभागितां प्रोत्साहयितुम् अनेकान् कार्यक्रमान् आयोक्ष्यते। अवधेयं यत् अद्य बेंगलुरु नगरे संघस्य अखिल भारतीय प्रतिनिधि सभायाः 3 दिवसीय राष्ट्रिय सम्मेलनस्य समापन विषये वार्ताहरान् सम्बोधयन् RSS इत्यस्य महासचिवः दत्तात्रेय होसबोले इत्येषः अवोचत् यत् एषः औपचारिकोत्सवः न भविष्यति,
तथापि अस्मिन् वर्षे विजयदशम्यां RSS इत्यस्य स्थापनादिने विविधाः प्रसारकार्यक्रमाः आरप्स्यन्ते। सः एतदपि अब्रवीत् यत् एते कार्यक्रमाः समाजस्य उन्नयनार्थं विभिन्नेषु कार्येषु सामाजिक सहभागित्वम् अन्वेषयति। होसबोले वर्यः अवदत् यत् सामाजिक सौहार्दं राष्ट्रिय एकतां च प्रोत्साहयितुं मूलस्तरे जनसम्पर्क कार्यक्रमाः भविष्यन्ति इति। Our aim is to reach every mandal or a basti. This has been our target, and next 6 months we are expecting to achieve this before the next Vijayadashmi, which is our target. This year has served as the preparatory year for us. Preparatory year in the sense one is expansion of the organizational activities, consolidation, improving the quality of the work, and also reaching out to various segments and preparing for the centenary year to expand and emphasize the activities that we have already been taking up, but giving a special focus on the same. औरंगजेब विवादस्य सम्बन्धे श्री होसबोले अकथयत् यत् औरंगजेबः भारतीय लोकाचारस्य सांस्कृतिक मूल्यानां च प्रतिनिधित्वं न करोति। अस्मिन्नेव उपक्रमे एकस्यान्यस्य प्रश्नस्य उत्तरं यच्छन् सः प्रोक्तवान् यत् धर्माधारितारक्षणं संवैधानिकं नास्ति इति। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रमद्य भारतीय स्वातन्त्र्य संग्राम दिवसमालक्ष्य भारतस्य स्वातन्त्र्य संग्रामस्य महाक्रान्तिकारिभ्यः शहीद ए आजम भगत सिंहाय, शिवरामराज गुरवे, सुखदेव थापराय इत्येतेभ्यश्च श्रद्धाञ्जलिं निवेदयति। इमे 31-19 अस्मिन्नेव दिने लाहौर नगरस्य सेंट्रल जेल इत्याख्ये कारावासे मृत्युदण्डेन दण्डिताः। साहसिकाः स्वातन्त्र्य सेनानिनः 28-19 दिसम्बर मासस्य 17 दिनाङ्के लाहौर नगरे ब्रिटिश आरक्ष्याधिकारिणः JP साण्डर्स इत्यस्य वधारोपेण अभियुक्तीकृताः आसन्। सहैव अन्ते च ते मृत्युदण्डेन दण्डिताः अभवन्। एतेषां बलिदानं भारतीय जनानां सामूहिक स्मृति पटले प्रगाढतया अंकितमस्ति, यः राष्ट्रं स्वातन्त्र्यस्य ऐक्यस्य च आदर्श पालनाय सर्वदापि प्रेरयति। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य हुतात्म दिवसमालक्ष्य स्वातन्त्र्य सैनिकेभ्यः भावमयं श्रद्धाञ्जलिं प्रत्यवेदयत्। सामाजिकान्तर्जालेन प्रकाशिते एकस्मिन् चलच्चित्र सन्देशे सः अवोचत् यत् स्वातन्त्र्यस्य न्यायस्य च कृते तेषां निर्भीक प्रयासः देशस्य जनान् सर्वदापि प्रेरयिष्यति। आज इतने वर्षों बाद भी अमर शहीद भगत सिंह, राजगुरु और सुखदेव के बलिदान की गाथा देश के बच्चे बच्चे की जुबान पर। शहीद दिवस पर मैं देश के लिए अपना सर्वस्व न्योछावर करने वाले सभी वीर वीरांगनाओं को कृतज्ञ राष्ट्र की तरफ से भावांजलि अर्पित करता हूं। युवा कार्यक्रम खेल मंत्री डॉक्टर मनसुख मांडविया दैनन्दिन जीवने नियमित व्यायामस्योपरि द्विचक्रिका यान चालनम् आलक्ष्य च बलम् अयच्छत्। तेन अद्य लखनऊ नगरात् फिट इंडिया संडेज ऑन साइकिल इति अभियानस्य आरम्भो विहितः। श्री मांडविया अवोचत् यत् द्विचक्रिका चालनेन शरीरः स्वस्थः भवति, सममेव पर्यावरणमपि संरक्षितं भवति। नवदिल्ल्यां खेलो इंडिया पैरा प्रतिस्पर्धासु लक्ष्यवेध प्रतिस्पर्धायां पैरालम्पिक पदक विजेत्री शीतल देवी इत्येषा स्वर्ण पदकं, पायल नागः इत्येषा रजत पदकं विजितवती। पुरुषवर्गे च श्याम सुन्दरः स्वर्ण पदकं, तोमन कुमारः रजत पदकं, राकेश कुमारः कांस्य पदकं विजितवान्। इति वार्ताः।